श्री राम राम रामे राम रामे मनोरमे सहस्रनाम दुल्यम राम राम वरानने राम राम वरानने राम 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 रामाय विमहे जानकी वल्लभाय धी चोदया रूराघवं दशरथात्मजमप्रमेयं सीतापतिं रघुकुलान्वयरत्नदीपम् आजानुबाहुम् अरविन्ददलाय रामं रामम् निशाचरविना दे सुद्रुमतले हईमे महामंडवे मध्ये पुष्प मणिमे वीरासने सुस्थित अग्रेवाचय प्रभंजन सुमिभ्य परम व्याख्यां भरता प्रदुतम रामं भजे श्यामल श्रीराम भजे श्यामल नमः गोष्पदीकृतवारासिं मसकीकृतराक्षसं रामायण महामालारत्नं वन्दे नीलात्मजम् अञ्जनानन्दनं वीरं जानकी शोकनाशनं कबीसमक्षहन्तारं वन्दे लङ्का अमिषीकृतमात्ताण्डं गोष्पदीकृतसागरं तृणीकृतदशग्रीवम् आञ्जनेयं नमाम्यहम् माम्यहम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्टं वातात्मजं वानरयोधमुक्षं श्रीरामदूतं दिदसा उल्लङ्घ्य सलिलं सलीलं यः शोकवाहिनीं जनकात्मजाया आदाय तेनेव ददाह लङ्कां नमामितं प्राञ्जलियाञ्जनेयम् आञ्जनेयमतिपाटलाननं काञ्चना पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनम् यत्र यत्र रघुनाथकीर्तनम् तत्र तत्र कृतमस्तकाञ्जलिम् परिपूर्णलोचनं परिपूर्णलोचिनम् मारुतिम् नमतराक्षसान्त न्दनहो हनुमन्तुडुनायकुडैमनकुन्दनिराश विदण्डिदण्डिनम्बुजयम्बुवरिकनुकं हनुमन्तु जयमौ हनुमन्तु निकिन्दतमुं जयमौ रघुरामु निदूतकहो जयमौ पवमानसुधाग्रनिके जयमौ श्रितमौ जयमौ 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 हनुमन्त महाबलवन्त महागुणवन्तमहामतिमन्तममुन् कनिकारमुदङ्गनिभ्रोमया निनुनेपु मा भजन्तु क्षोमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कवीन्द्रस्य महात्मनः स्वापकाले पठेन् नित्यम् यात्राकाले विशेषतः